वासुदेवा श्री श्याम नारायण हे मुकुंद लक्ष्मीपते केशव वासुदेव। नमो भगवते वासुदेवाय। तस्मोत्सवराजोवाच यया गुप्तसहस्राक्ष सवाहन विभूषणिकान् क्रीडनिव विनिर्जित्य त्रिलोक्या भुजे श्रियं भगवंस्तन्ममाख्यायि परमनारायणात्मकं यददायिन शत्रुणेन गुप्तोदयं निदेशे वृता पुरोहितस्त्वाष्टो महेन्द्रायानुपृच्छते नारायणाख्यं परमः तदेकमना शृणो विश्वरूपोवाच दौतां कृपाणिराचम्य सपवित्र उदङ्मुखकृतस्वाङ्गकरण्यासो मन्त्राभ्यां भाग्यत सुजे नारायणमयं परमसन्नियद्भयागते पादयो जानुर्गुरुदरे विद्यतो रसि मुखे शिरस्यानुपूर्वतोङ्कारादिं ॐ नमो नारायणायेति विपर्यमेव विवा करण्यासं तदा कुर्यात् द्वादशाक्षरविद्यायाः प्रणवादियकारान्तं मङ्गुल्यं गुष्टपर्वशो न्यसेद्विदय ओङ्कारं विकारं मनमूर्धनि सकारं तु भ्रुवर्मध्ये नकारं शिखया दिशेत बेकारं नेत्रैर्विजनकारं सर्वसन्धिषु मकारमास्त्रमुद्दिश्य मन्त्रमुत्तिर्भवेत् बुधः विसर्गं पठन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् सर्वशक्तिविद्युतां विद्यादेतपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विधर्मान् मम सर्वरक्ष्यं नस्त्रामि पद्मपदकेन्द्रपृष्ठे तरारि चर्मशिखरेषु चापापासं ददानोष्टगुणोष्टभाव जलेषु मां रक्षतु मस्य मूर्तिर्यादौ गणेभ्यो वरुणस्य पादस्थलेषु माया पटुमां मनोव्याप्ति विक्रमके पदु विश्वरूप दुर्गेश्वरव्याधिमुखादिषु प्रभो पायनिशिम्भु सुरयूतपारे विमुञ्चतो यस्य मदाघासम् दिशो विनेदुर्णपदं सगर्भा रक्षतसो माधुनियज्ञकल्पस्वतं च योनि तदरो वराह रामो त्रिकूटे सुतपि प्रवासे स लक्ष्मणो व्यवर्ता कृतोऽस्मान् मामुग्रधर्मादग्रा प्रमादा नारायण पादो नरसास ततस्तयोगान्तयोगनाथ पायतोनेश कपिला कर्मबन्धा सनत्कुमारो बतुकामदेवादय शीर्षामां कटिदेव हेलना देवस्य वर्य पुरुषार्थनाधरा कुर्मो हरिर्मामिरया दशेषा धन्वन्तरिर्भगवान् पादपत्वात् द्वन्द्वद्भयाद्रिशवो निर्जितात्मा यज्ञस्य लोकादवतार्जनन्ता बलोगणा क्रोधवसादयिन्द्रा द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणा प्रमादा कल्के कले कालमलात् प्रभातु धर्मापनायुर्कृतावतार मां केशवो गलया प्रादरभ्यात् गोविन्दासङ्गममात्तवेणु नारायण प्राणौदातसखेर् मध्यन्दिने विष्णुररीन्द्रपाणि देवो वराणे मधो प्रधन्वासायं त्रिधामा वधुवादो मां दोषि ऋषिकेशौदात्तपात्रे निशीतैको पद्मनाभ श्रीवत्सरामपरात्रैष प्रत्युषेशोषितरो जनार्दन दामोदरोऽप्यधनुसन्धिं प्रभाते विश्वेश्वरो भगवान् कालमूर्ति चक्रं युगान्ता नलतिग्मनेमि ब्रह्मसमन्ता भगवद्प्रयुक्तं तद्दग्नि तद्दग्निसैन्यमासु कक्षे यथा गले सनिस्पर्शन विस्फुलिङ्गे निष्पीड्य निष्पीड्य चिता प्रियासि कुष्माण्डवैनायकयक्ष रक्ष्योद्भूतकां शृणय शृणयानि त्वं याददान प्रमतपेदमात्रे पिशाचविप्रघोरदृष्टिं नरेन्द्र भिन्नाभय कृष्णभोरितो भीमस्वनो निहृदयानि कम्पयन्तं तिग्मदारा शिवरारि सैन्यामि च प्रमुक्तो मम चिन्ति चिन्ति चक्षुर्धर्म चतचन्द्रचालय द्वेषामो नाम पापचक्षुषाम्। ॐ।